मंद न्यूज चैनल डीडी न्यूज, केवल खबर पूरी खबर। प्रधानमंत्री नरेंद्र मोदी फ्रांस देशीयेन राष्ट्रपतिना इमैनुअल मैक्रो वर्येण साकं दूरभाषमाध्यमेन चर्चयत्। विनाशकारी प्रचंड अरण्याग्निं सम्मुखीकर्तुं भारतस्य ऐक्यं समुपदिष्टं प्रधानमन्त्रिणा। भारत फ्रांस देशयोः रणनीतिक सहमत्यन्तर्गतं विधीयमानेन द्विपाक्षिक सहयोगेन सहैव वैश्विकेषु क्षेत्रीय महत्वविषयेष्वपि चर्चितम्। भाजपा दलीये उपवेशने दिल्ल्यां बिहार राज्यीयं राजनीतिक संकटस्थितिः चर्चिता। भाजपा दलं राज्ये लालू प्रशासनस्य प्रत्यागते सति चिन्तां प्राकाटयत्। संसत्पर्यन्तं संघर्षाय समाहूतम्। देशस्य नैकेषु राज्येषु धारासारवृष्टेः कारणात् जनजीवनम् अस्तव्यस्तायितम्। मध्यप्रदेशस्य नैकेषु स्थलेषु अतिवृष्ट्या जनजीवनं दुष्प्रभावितम्। राज्यस्य 13 जनपदेषु ऋतुविज्ञान विभागः अतिवृष्टेः सञ्चेतनां प्रासारयत्। नैकेषु स्थलेषु जनाः ससुरक्षं विमोचिताः सम्प्रापिताश्च। मुख्यमंत्री चौहानः स्थितिं समैक्षत। ओडिशा हिमाचलयोः अपि नद्यः संकटचिह्नम् अतिक्राम्य प्रवहन्ति। अपि च विदेश व्यवहार मंत्री डॉक्टर सुब्रमण्यम जयशंकरो बैंकॉक नगरे भारतीय समुदायं समबोधयत्। अभिनव भारतस्य उपलब्धयः आकांक्षाश्च चर्चयत्। तैलमूल्यानि आलक्ष्य समुदीरयत् यत् भारतं स्वीय हितं निध्याय उचित व्यवहारम् ईहते। अपि च सद्यस्तन क्रीडावार्ता। दिल्ली उच्च न्यायालयः प्रशासक कार्यसमित्यै भारतीय ओलंपिक संघस्य कार्यप्रणालीं समर्पयत्। अपि च कार्यसमितौ क्रीडकानां न्यूनातिन्यूनं 25% सहभागार्थम् अपि समादिष्टवत्। डूरंड चषक स्पर्धा श्रृंखलायां मोहम्मडन एससी इत्येतस्य विजयेन सह आरम्भः। प्रथमे द्वन्द्वे विजेतारं एफसी गोवा इत्येनं विरुध्य 1-0 अंकत्रयेण पराजयत्। अभिवादये, अहमस्मि संजय दत्त सतीः। अत्र भवताम् अत्र भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी फ्रांस देशीयेन राष्ट्रपतिम् इमैनुअल मैक्रो इत्येनं व्यलपत्। प्रधानमंत्री ट्वीट संदेश माध्यमेन अकथयत् यद् असौ विनाशकारी अरण्याग्नि विप्लवं सम्मुखीकर्तुं फ्रांस देशेन सह भारतस्य ऐक्यं समुपदर्शयत्। अस्मिन् अवधौ भारत फ्रांस रणनीतिक सहमत्यन्तर्गतं विधीयमान द्विपाक्षिक सहयोगस्य क्षेत्रीय महत्वस्य च अन्य विषयेष्वपि चर्चितम्। प्रधानमंत्री समुदीरयत् यद् भारतं फ्रांस देशं खाद्योर्जा सुरक्षयोः वैश्विक समाह्वानानि सम्मुखीकर्तुं सहयोगस्य घनिष्ठतां स्थापयितुं सहमतिरपि अभिव्यञ्जिता। राजधान्यां दिल्ल्यां मंगलवासरे बिहार भाजपा एककस्य उपवेशनम् अभवत्। दिल्ली मुख्यालये सञ्जात एतम् उपवेशनं 4 होरात्मकं यावत् प्रचलितम्। उपवेशने भाजपाध्यक्षः जेपी नड्डाः, गृहमंत्री अमित शाहः च मुख्यत्वेन भागम् अभजताम्। उपवेशने अचिरमेव बिहारे समुत्पन्न राजनीतिक स्थितौ भृशं चर्चा अभवत्। एतस्मिन् उपवेशने बिहार प्रदेश भाजपाध्यक्षः संजय जयसवालः, सुशीला मोदी, बिहारस्य पूर्व उपमुख्यमंत्री रेणु देवी, तारकिशोर प्रसादः, नवल किशोर यादवः, जनक रामः, केंद्रीय मंत्री गिरिराज सिंहः, गृहराज्य मंत्री नित्यानंद रायः, रविशंकर प्रसादः, राधा मोहन सिंहः, शाहनवाज हुसैनः, सम्राट चौधरी प्रभृतयः भाजपा नेतारः उपस्थिताः आसन्। एतस्मिन् अवसरे बिहार प्रदेश भाजपाध्यक्षः संजय जयसवालः उक्तवान् यत् बिहारे नवनिर्मितं प्रशासनं राज्ये पुनः अराजकतायाः स्थितिम उत्पादयति इति। मुद्दों पर काफी गहन और विस्तृत चर्चा हुई है। यह जग जाहिर है कि यह जो गठबंधन बना है यह जनता को धोखा देने वाला गठबंधन है और
लालू राज को पुनः वापसी करने का एक पिछले दरवाजे से प्रयास करने वाला यह गठबंधन है और इसके विरोध में हम सड़क से लेकर सदन तक संघर्ष करेंगे। भारत थाईलैंड देशयोः संयुक्तायोगस्य नवमे उपवेशने सहभागार्थं विदेश व्यवहार मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरो बैंकॉक नगरे विद्यते। मंगलवासरे डॉक्टर जयशंकरः तत्रत्य भारतीय समुदायेन सह मेलनम् अकरोत्। अस्मिन् अवधौ विदेशमन्त्री जयशंकरः तैः सह अभिनव भारतस्य उपलब्धयः आकांक्षाश्च समामन्त्रयत्। सममेव असौ भारतस्य प्रगत्यर्थं भारतीय समुदायस्य अस्य योगदानं श्लाघयत्। बैंकॉक नगरे भारतीय समुदायं संबोधयन् विदेश मंत्री डॉक्टर जयशंकरो अवादीत् यत् वर्तमानकाले तैलवात्योः मूल्यम् अनुचितरूपेण अधिकम् अस्ति। एतत् संकटं समाधातुं भारतं स्वीय समुचित लाभाय अत्युत्तमं निर्णयं कर्तुम् ईहते। अस्यां स्थितौ अग्रे वर्धते च। Are unreasonably high. Okay. Not only are oil prices high, so are gas prices. A lot of them, lot of traditional suppliers to Asia are also diverting them to Europe, because Europe is buying less oil and gas from Russia, or can buy less gas from Russia. So Europe is also actually buying much more from the Middle East and from other sources who would have supplied India. So it is a situation today where every country will try naturally to get the best deal possible for its citizens. I have a country which has a per capita income of $2,000. These are not people who can afford higher energy prices. It is my obligation, my moral duty to actually ensure that I get them the best deal that I can from the world. देशस्य नैकेषु राज्येषु जलाप्लावनस्य प्रकोपः दरीदृश्यते। मध्यप्रदेशे अतिवृष्टिकारणेन नैकाः नद्यः संकटचिह्नम् अतिक्राम्य प्रवहन्ति। जलाप्लावनकारणेन सामान्य जनजीवनं पूर्णरूपेण दुष्प्रभावितमस्ति। भोपालनगरं समेत्य प्रदेशस्य नैकेषु भागेषु अतिवृष्टिकारणेन स्थितिः दुरापन्ना इव सञ्जाता। ऋतुविज्ञान विभागः आगामी 24 होरासु प्रदेशस्य 13 जनपदेषु अतिवृष्ट्यर्थं संचेतनां प्रासारयत्। ऋतुविज्ञान विभागेन खरगोन, बुरहानपुर, बैतूल चेति जनपदेषु अतिवृष्टिः संभाविता। एतेषु राज्येषु रक्तवर्णीया संचेतना प्रसारिता अस्ति। एतद् अतिरिच्य नैकेषु भागेषु अवधानतापरा संचेतना अपि प्रसारिता। कतिपयेषु जनपदेषु वृष्टिसंभावना अपि अभिव्यक्ता अस्ति। अतिवृष्टिकारणेन भोपालं समेत्य नैकेषु जनपदेषु विद्यालयाश्चापि पिनद्धाः इति। ओडिशायाम् अपि विगतेभ्यः नैकेभ्यः दिवसेभ्यः अनवरत वृष्टिकारणेन जगत्सिंहपुर जनपदस्य देवी नद्याः जलस्तरं विवर्धितम्। अनेन सहैव हाटी नद्याम् अपि तीव्र जलप्रवाहेण कालाहांडी जनपदस्य जूनागढ़ क्षेत्रे जलौघस्थितिः समुत्पन्ना। अवधेयास्पदं वर्तते यत् राष्ट्रीय आपत्मोचन बलस्य नैकानि दलानि साहाय्योद्धारकार्येषु जवीयस्य गत्या संलग्नानि सन्ति। गुजरातस्य सूरत नगरे अतिवृष्टिकारणेन नगरस्य नैकेषु भागेषु जलौघस्थितिः जाजायत। नगरे नैकेषु भागेषु अतिवृष्टिर्जायते, येन हि नैकेषु स्थलेषु जलपूरणं सञ्जातम्, येन हि जनाः संकटं सम्मुखीकुर्वन्ति इति। देशे राष्ट्रव्यापी सूच्यौषधीकरण प्रयोगाभियानान्तर्गतं जवीयस्य गत्या प्रवर्धते। सूच्यौषधीकरण प्रयोगाभियानस्य 8सप्तत्यधिक-500तमे दिवसे सायं 7 वादनं यावत् 22 लक्षाधिकानि सूच्यौषधीकरणानि जनेभ्यः प्रदत्तानि। अभियानस्य अन्तर्गतं साम्प्रतं यावत् 52 लक्षोत्तर 8,200 कोटितोप्यधिकानि सूच्यौषधानि प्रदत्तानि।
केन्द्रीय शिक्षा मंत्रिणा धर्मेन्द्र प्रधानेन जनाः प्रार्थिताः यत् ते नूतन पाठ्यक्रमं विकसितुं नागरिक राष्ट्रीय पाठ्यक्रम प्रारूप सर्वेक्षणे भागं गृह्णीयुः। तेन उक्तं यत् राष्ट्रीय शिक्षा नीति 2020 इत्येतस्याः अनुरूपं राष्ट्रीय पाठ्यक्रम प्रारूपः विकसित भारतं निर्मातुं महत्वपूर्णः भविष्यति। ध्येयमिदं यत् शिक्षा मन्त्रालयेन राष्ट्रीय पाठ्यक्रम प्रारूपस्य विनिर्धारणाय पाठ्यक्रमं पाठ्यपुस्तकानि अन्य सम्बद्ध सामग्रीं च सज्जीकर्तुं अंतर्जालीय विचार विमर्शः आरब्धः कृतः, यस्मिन् सामान्य जनेभ्यः परामर्शाः समामन्त्रिताः सन्ति। दिल्ली स्थितेन उच्च न्यायालयेन भारतीय ओलंपिक संघस्य नेतृत्वं प्रशासकानाम् एकस्यै समित्यै प्रदत्तम्। न्यायमूर्तेः नवजीरी वर्यस्य न्यायमूर्तिः मनमोहन वर्यस्य च पीठं निष्कर्षं प्रदत्तवान् यत् यदि कोऽपि क्रीडा महासंघः विधेः पालनं नैव करोति तर्हि तस्मै प्रशासनात् मान्यता नैव प्रदास्यते। सहैव तस्य सर्वविधं सौविध्यं तत्समये एव समापयिष्यते। पीठेन स्वनिर्णये उक्तं यदि भारतीय ओलंपिक संघः निर्धारित समय सीमायाम् अनुपालनं नैव करिष्यति तर्हि एतस्य मान्यता निलम्बिता भविष्यति इति। वाणिज्योद्योग मंत्री पीयूष गोयलः दिल्लीस्थ भारतीय प्रौद्योगिकी संस्थानस्य एकस्याः प्रयोगशालायाः उद्घाटनं कृतवान्। एतस्मिन् अवसरे तेन उक्तं यत् भारतं विकसित राष्ट्ररूपेण स्थापयितुं कृत्रिम बुद्धिमत्ताधारिता एषा पद्धतिः महत्वपूर्णकरं सेत्स्यति। अनया सार्वजनिक वितरण प्रणाल्याम् अपि साहाय्यं भविष्यति। अनया पद्धत्या सार्वजनिक खाद्यस्य संरक्षणं वितरणं च आधुनिकं भविष्यति। नूतन पद्धतिरेषा सामाजिक कार्यक्रमैः वंचितवर्गं मुख्यधारायां सम्मेलितुं साहाय्यम् उपकल्पयिष्यति इति। A nation which is meeting its sustainable development goals well in advance, many years before the rest of the world. And that can only happen when you, the bright young boys and girls here, the faculty of IIT, all of you all come up with these new solutions, new ideas, which can help us make this nation a better place to live in, which can help us make life easier for the common citizen. चीन देशस्य उच्च प्रौद्योगिकी संपन्नः एकः अनुसंधान जलपोतः श्रीलंकायाः दक्षिण जलपोतपत्तनं सम्प्राप्तवत्। एषः जलपोतः ऑगस्ट मासस्य 22 दिनाङ्कं यावत् अत्रैव स्थास्यति। पूर्वम् एतस्य जलपोतस्य जलपोतपत्तने प्रापणम् अगस्त मासस्य 11 दिनाङ्के निश्चितं जातं, परं श्रीलंकायाः अधिकारिणः अनुमतिं नैव प्रदत्तवन्तः, येन एतस्य आगमने विलम्बः सञ्जातः। भारतम् आशंकां कृतवत् यत् श्रीलंकायाः जलपोतपत्तने एतस्य जलपोतस्य स्थिते सति अस्य निरीक्षण प्रणाल्या भारतीय प्रतिष्ठानानां गुप्तसूचनानाम् एकत्रीकरणं भवितुमर्हति। श्रीलंकायाः विदेश मन्त्रालयेन एतस्मिन् सन्दर्भे विगत सप्ताहे उक्तं यत् एतत् प्रकरणं परस्पर विश्वासेन सार्थक संवादेन मैत्री भावेन च समाधातुं संबंधित पक्षैः सह उच्चस्तरे विचार विमर्शानन्तरं चीनदेशस्य अनुमतिः प्रदत्ता इति। एशियायाः सर्वाधिक प्राचीन पादकन्दुक प्रतिस्पर्धा मालिकायाः डूरण्ड चषक स्पर्धा श्रृंखलायाः 31 संस्करणस्य उद्घाटनं मंगलवासरे समभवत्। उद्घाटनद्वन्द्वे मोहम्मडन SC इत्येतेन दलेन FC गोवा इत्येतत् दलम् एकं विरुध्य अंकत्रयेण पराजितम्। ध्येयमिदं यत् डूरण्ड चषक स्पर्धा श्रृंखलायाः इतिहासे प्रथमवारम् एव 20 दलानि भागं गृह्णन्ति। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।
पेड़ लगाओ, पानी बचाओ, जनसंख्या को जनबाढ़ न बनाओ। IME साहिब